शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः धीमः प्रमद आनन्दो सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनालम्पटो भीमो मेघनाथो गणञ्जयः विनायको विरूपाक्षो धीरः शूरो वरप्रदः महागणपतिर्बुद्धिप्रियो क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षो उमापुत्रो घनाशनः कुमारगुरुईशानपुत्रो मूषकवाहनः सिद्धिप्रजः सिद्धिपतिः सिद्धिः सिद्धिविनायकः विघ्नोत्तुङ्गभुजो सिंहवाहनो मोहिनीप्रियः कटिकण्ठो राजपुत्रः शकलः संविदामितः कूष्माण्डगणसम्भूतर्दुर्जयो दुर्जयो जयः भूपतिर्भुवनेशश्च भूतानाम् पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्घृणः कविः कवीनाम् ऋषभो ब्रह्मण्यो ब्राह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थो सूर्यमण्डलमध्यगः कराहरिध्वस्तसिन्धुसलिलोपूषदन्तभित् उमाङ्गकेळी कुतुकी मुक्तिदः कुलपालकः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यः दृश्यश्रीः पादाहत्याजितक्षितः सद्यो जातः स्वर्णभुजो मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रहसनो गुणीनादप्रतिष्ठितः स्वरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खड्गधरो खण्डेन्दुकृतशेखरः चित्राङ्गश्यामदशनो भालचन्द्रश्चतुर्भुजः योगाधिपो तारकस्थो पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गणपतिध्वजी देवदेव स्मरप्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्रजिनाम्बरा इच्छाशक्तिधरो देवत्राता दैत्यविवर्धना शम्भुवक्त्रोद्भवः शम्भुकोपघ्नः शम्भुहास्यभूः शम्भुतेजः शिवाशोकहरी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्तुनी भवः यज्ञकायो महीनादो गिरिवर्षशुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्मवोर्ध्नाककुच्छ्रुतिः ब्रह्माण्डकुम्भचिद्व्योमफालः सत्यशिरोरुहः जगज्जन्मलयोन्मेषनिमेषोऽग्निर्कसोमदृक् गिरीन्द्रैकरथो धर्मो धर्मिष्ठो नाम बृंहितः ग्रहर्षदशवो वाणी जिह्वो वासवनासिकः कुलाचलाम्पः सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलिको तारकानखः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोत्कटः व्योमनाभः श्रीहृदयो मेरुपृष्ठोर्नवोदरः कुक्षिस्थयक्षगन्धर्वरक्षः किन्नरमानुषः पृथ्वीकटिः सृष्टिलिङ्गः शैलो रूदग्रजानुकः पातालजङ्घो मुनिपत्कालाङ्गुष्ठत्रयीतनुः
ज्योतिर्मण्डलम् लाङ्गूलो हृदयालाननिश्चलः हृत्पद्मकर्णिकाशायी वियत्केलिसरोरुहः सद्भक्तध्याननिगलो पूजावारिनिवारितः प्रतापी काश्यपसुतो गणपो विटपीबली यशस्वी धार्मिकस्वोजाः प्रमथः प्रमथेश्वरः चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्रशिरोधृतपदज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीर्भोगदाभूषितासनः सकामदायिनी पीठस्फुरदुग्रासनाश्रयः तेजोवती शिरो रत्नः सूत्या नित्यवतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः विपिपद्मासनाधारो वह्निधामत्रयालयः उन्नतप्रपदो गूढगुल्फः संवृतपार्ष्णकः पीनजङ्घाः शिष्ठजानुस्थूलरूपोन्नमत्कटिः निम्ननाभिस्थूलकुक्षिर्पीनवक्षार्बृहद्भुजः पीनस्कन्धो कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्गरक्षदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूरकर्णो निबिडमस्तकः स्तम्भकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटको सर्पग्रेवेयकाङ्गदः सर्पकक्षोदराबन्धो सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्ते क्षणो रक्तकरो रक्तपाल्वोष्ठपल्लवः श्वेतश्वेताम्बरधरो श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरबीजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वाभरणभूषाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः सर्वदैककरः शार्ङ्गी बीजापूरगदाधरः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशोधृतोत्पलशाली मञ्जरीभृत्स्वदन्तभृत् कल्पवल्लिधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रवान्मुद्गरायुधः पूर्णपात्रीकम्बुधरो विधूतारिसमोहकः मातुलुङ्गधरो चूतकलिकाभृत्कुठारवान् पुष्करस्थः स्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरी नाथो विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोहरः रमा रमेश पूर्वाङ्गो दक्षिणो मामहेश्वरः महीवराह वामाङ्गरति कन्दर्प पश्चिमः आमोदमोद जननः स्वप्रमोद प्रमोदनः समेधित समृद्ध श्रीर्बुद्धिः सिद्धिप्रवर्तकः दत्त सौमुख्य सुमुखः कान्ति कन्दलिताश्रयः मरणावत्याश्रिताङ्घ्यः कृत वैमुख्य दुर्मुखः विघ्नसम्पल्लतोपघ्नो नदोन्निद्रमदद्रवः विघ्नतृण्विघ्नजरणो द्राविणी शक्तिसत्कृतः तीव्रप्रसन्ननयनो ज्वालिनी पालनैकऋक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्रः श्रीरधिष्ठितवसुन्धरः वसुधारामनो मोद महाशङ्खनिधिप्रभुः नमद्वसुमली मौळि महापद्मनिधिप्रभुः सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः उग्रः प्रत्यग्रनयनो दिव्यास्त्राणाम् प्रयोगवान् ऐरावतादि सर्वाशा वारणावरुणप्रियः वज्राद्यस्त्रपरीवारो गणचण्डसमाश्रयः जयो जय परिवारो विजयो विजयावहः अलितार्जितपादाब्जो नित्यावतंसितः विलासिनीकृतोल्लासः शौण्ये सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलः
इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिनिषेवितः तुभगासंश्रितपदो ललिता ललिताश्रयः कामिनी कामनः कामो मानवीकेलिलालितः सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरेश्वरः नलिनी कामुको वामा रामा ज्येष्ठा मनोरमः रौद्री मुद्रितपादाब्जो हुम्बीस्तुङ्गसशक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासो मधुघास्तिरलोचनः उच्छिष्टगणेशो गणनायकः सर्वकालिकसंसिद्धिर्नित्यशैव दिगम्बरः अनपायोऽनन्तदृष्टिरप्रमेयोऽन्तरामरः अनाविलो प्रतिरथो अच्युतो अमृताक्षरः अप्रतर्क्योक्षयोजय्यो अनाथश्च अनामयः अमोघसिद्धिरद्वैतो अघोरो प्रतिमाननः अनाकारोऽभिभूम्यग्निबलघ्नो व्यर्ततिक्षणः आधारपीठ आधाराधेयवर्जितः आखुवाहनकेत्वाशापूरकाखुमहारणः इक्षुसागरमध्यस्थो इक्षुभक्षणलालसः इक्षुचापातिरेकश्रीरिक्षु